नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पितमातृता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकः श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रतिकर्मव्यवस्थोपपत्तिः इति प्रकरणम् अस्माभिः आरब्धम्। तत्र प्रधानः प्रश्नः अयमेव यत् विश्वस्य यदि आध्यासिकत्वं स्यात् तर्हि प्रातिभासिकस्थले यथा विषयेन्द्रियसन्निकर्षाधीना व्यवस्था वर्तते तथा विश्वस्य आध्यासिकत्वे घटपटादिप्रपञ्चे सा व्यवस्था न भवितुम् अर्हति। तत्र इदं समाधानमुक्तं किञ्चित् वैलक्षण्यमस्ति प्रातिभासिकस्थलापेक्षया। प्रातिभासिकस्थले तावत् प्रातिभासिकं वस्तु तद्विषयकज्ञानं च युगपज्जायते, अतः तत्र विषयेन्द्रियसन्निकर्षाधीना व्यवस्था नास्ति। व्यावहारिकस्थले तथा न। घटादीनां पूर्वमेव चैतन्याध्यासो वर्तते, वृत्तिस्तु पश्चाज्जायते इन्द्रियसन्निकर्षादिकं तदर्थम् अपेक्षितम्, अतः प्रतिकर्म व्यवस्था उपपद्यते इति संक्षेपेण समाधानमुक्त्वा स्वकीया प्रक्रिया निरूपिता। तत्रापि सम्बन्धार्थावृत्तिः इति एकं मतम्, आवरण अभिभवार्थावृत्तिः इति अपरं मतम्, अभेदाभिव्यक्त्यर्थावृत्तिः इति तृतीयं मतम्। प्रत्येकं मतं कस्मिन् पक्षे योजनीयम् इत्यपि स्पष्टं विविच्य सिद्धिकारैरुक्तमस्ति। तथा च तत्तत्प्रक्रियानुसारेण प्रतिकर्म व्यवस्था सम्यक् एव उपपादयितुं शक्यते इति संक्षेपेण उपोद्घातरूपेण स्वकीया प्रक्रिया निरूपिता। एतदुपरि न्यायामृतकारैः केचन प्रश्नाः क्रियन्ते, तेषां प्रश्नानां समाधानं सिद्धिकारैर्वक्तव्यं। तदर्थम् अग्रिमः ग्रन्थः आरभ्यते। तत्र इदं स्मर्तव्यं, विषकलिताः प्रश्नाः भवन्ति, उपरि उपरि चिन्तनं नास्ति। कश्चित् प्रश्नः पृष्टः, तस्य समाधानम् आगतम्, इदानीं प्रकारान्तरेण अन्यः एव प्रश्नः क्रियते। तत्र प्रश्नयोः कश्चित् समीचीनः सम्बन्धो नास्ति। केनचित् क्रमेण प्रश्नाः कृताः सन्ति, कदाचित् अस्यां प्रक्रियायां प्रश्नः कृतः, कदाचित् अन्यस्यां प्रक्रियायां प्रश्नः कृतः। येन क्रमेण प्रश्नः क्रियते तेनैव क्रमेण समाधानं सिद्धिकारैरुच्यते, अतः परस्परं संगतिर्नास्ति इति आक्षेपो न भवति। येन क्रमेण प्रश्नाः सन्ति ते विषकलिताः सन्ति, तेषां परस्परं सम्बन्धो नास्ति, उपरि उपरि चिन्तनं नास्ति। एका कोटिरुक्ता, तस्य समाधानं जातम्, इदानीम् उपरि चिन्तनं न कृतम्, अन्यः प्रश्नः पृष्टः, तर्हि अन्यस्य प्रश्नस्य समाधानम् उच्यते इति स्थितिः। प्रथमः प्रश्नः अत्यन्तं सरलो वर्तते। अस्माभिः प्रकरणान्तरे सः प्रश्नः अवलोकितः एव। प्रश्नः कः इत्युक्ते,
इयं प्रतिकर्म व्यवस्था नोपपद्यते इति प्रथमतः प्रतिज्ञा न्यायामृतकाराणां। कुतः न उपपद्यते इत्युक्ते प्रातिभासिकस्थले प्रतिकर्म व्यवस्था नास्ति, व्यावहारिकस्थले प्रतिकर्म व्यवस्था अस्ति इति त्वया उच्यते। तत्र किं कारणं? प्रातिभासिकस्थले तावत् विषयेन्द्रियसन्निकर्षः उपपादयितुं न शक्यते। विषयेन्द्रियसन्निकर्षजन्यं ज्ञानं तत्र नास्ति। विषयः ज्ञानं च युगपद् उत्पद्यते। विषयेण सह सन्निकर्षः अपेक्षितः चेत् विषयस्य प्राक् सत्वम् अपेक्षितं। प्रातिभासिकस्थले तन्नास्ति। अतः तत्र प्रतिकर्म व्यवस्था नास्ति, विषय इंद्रिय सन्निकर्षाधीना व्यवस्था नास्ति इति सिद्धान्तिना उक्तम्। किन्तु व्यावहारिकस्थले तु विषयः वर्तते, तेन सह सन्निकर्षो भवति, तदाकारवृत्तिर्जायते इत्यादि क्रमेण प्रक्रिया निरूप्यते भवता। किन्तु इदं न उचितं। कुतः उचितं नास्ति इत्युक्ते वृत्तेः प्राक् घटादीनां सत्वं त्वया अङ्गीक्रियते चेत् घटस्य कल्पितत्वं न स्यात्। भवता कल्पितत्वं वक्तव्यं, भवता घटपटादीनां कल्पितत्वं वक्तव्यं। तदर्थं प्रतिभासमात्रशरीरत्वम् अपेक्षितम्। घटपटादीनां कल्पितत्वम् अङ्गीक्रियते न वा? घटपटादीनां कल्पितत्वम् अङ्गीक्रियते। तर्हि कल्पितत्वम् अस्ति चेत् प्रतिभासमात्रशरीरत्वम् अपेक्षितमेव। प्रतिभासमात्रशरीरत्वं प्रातिभासिकस्थले शुक्तिरूप्यादेः त्वया अङ्गीकृतं, किन्तु घटादेस्तु प्रतिभासमात्रशरीरत्वं त्वया नाङ्गीक्रियते। यदि घटादीनां कल्पितत्वम् अस्ति तर्हि प्रतिभासमात्रशरीरत्वम् अपेक्षितम् इति। अयं प्रश्नः पूर्वम् अपि कृतः इत्युक्ते तत् प्रकरणं तु पश्चाद् वर्तते, अस्माभिः पूर्वमपि दृष्टः। तस्य तत्र समाधानमुक्तमासीत्। प्रतिभासमात्रशरीरत्वे अथवा कल्पितत्वे किं प्रयोजकम्? प्रतिभासमात्रशरीरत्वं तत्र कल्पितत्वे प्रयोजकं न, किन्तु सादिकल्पकवत्वं, प्रतिभासमात्रशरीरत्वे कल्पितत्वं प्रयोजकं न, किन्तु सादिकल्पकवत्वं, विद्या अनिवृत्ति प्रयुक्त अप्रयुक्त निवृत्ति प्रतियोगित्वम् इत्यादि प्रयोजकम् अथवा प्रागभाव प्रतियोगित्वम् इत्यादि प्रकारान्तरेण अस्य प्रश्नस्य समाधानम् अस्माभिः दृष्टमेव वर्तते। अत्र तु अस्य प्रश्नस्य अन्यत् समाधानम् उच्यते। प्रश्नः कः? यदि घटादेः पूर्वं सत्वम् अङ्गीक्रियेत तर्हि केवलं विषयेन्द्रियसन्निकर्षाधीना व्यवस्था भवता उपपादयितुं शक्येत, किन्तु सा व्यवस्था न उपपादयितुं शक्यते, यतो हि घटादीनां प्रतिभासमात्रशरीरत्वं वर्तते। घटादीनां प्रतिभासमात्रशरीरत्वं वर्तते इति कथम् उच्यते इत्युक्ते भवान् एव घटादीनां कल्पितत्वं स्वीकरोति। तर्हि कल्पितत्वमस्ति चेत् प्रतिभासमात्रशरीरत्वं भवेदेव, अतः विषयेन्द्रियसन्निकर्षाधीना व्यवस्था नैव उपपद्यते इति प्रश्नकर्तुः आशयः अस्ति। तत्र किं समाधानम् इत्युक्ते आदौ एका अवान्तरशङ्का कर्तुं शक्यते। कल्पितत्वम् अस्ति चेत् प्रतिभासमात्रशरीरत्वं भवेत् इति त्वया उच्यते। तत्र एवं वदामः, कल्पितं द्विविधं, किञ्चित् प्रातिभासिकं किञ्चित् व्यावहारिकं। तर्हि प्रातिभासिकं कल्पितं वर्तते चेत् तत्र प्रतिभासमात्रशरीरत्वम् अस्तु, व्यावहारिकस्थले प्रतिभासमात्रशरीरत्वं मास्तु। कल्पितस्य द्वैविध्यं स्वीकर्तुं शक्यते किल इत्युक्ते केषुचित् उभयत्र कल्पितत्वं वर्तते। प्रातिभासिके अपि कल्पितत्वं वर्तते, व्यावहारिके अपि कल्पितत्वं वर्तते, किन्तु द्वयोरपि कल्पितत्वयोः किञ्चित् वैलक्षण्यम् अस्ति। कल्पितत्वविशेषः प्रातिभासिके वर्तते, तेन कल्पितत्वविशेषेण काल्पनिकत्वविशेषेण इति अत्र पदमस्ति, अर्थः समानः। काल्पनिकत्वविशेषः प्रातिभासिके अस्ति, सः काल्पनिकत्वविशेषः प्रतिभासमात्रशरीरत्वे प्रयोजकः इति अस्तु। व्यावहारिकस्थले तादृशः कल्पितत्वविशेषो मास्तु।
कल्पितत्वम् अपेक्षितम् इत्युक्ते प्रतिभासमात्रशरीरत्वमेव अपेक्षितमिति कुतः ज्ञाननिवर्त्यत्व रूपं कल्पितत्वम् अन्यत् किञ्चिदस्तु ज्ञाननिवर्त्यत्वम् अस्ति चेत् कल्पितत्वं भवति केवलं प्रतिभासमात्रशरीरत्वम् अस्ति चेदेव कल्पितत्वं भवेदिति को नियमः इति मध्ये एका शङ्का कर्तुं शक्यते तत्र प्रश्नकर्ता उच्यते तदानीं गौरवं भवति एतादृशं कल्पितत्वस्य द्वैविध्यं स्वीक्रियते चेत् गौरवं भवति एकमेव कल्पितत्वं भवतु सर्वापि व्यवस्था सम्यक् उपपादयितुं शक्यते कथम् उपपादनीया इत्युक्ते प्रतीतिः उपपादनीया वर्तते पश्यन्तु अस्माभिः घटपटादीनां प्रतीतिः इन्द्रियसन्निकर्षाधीना प्रतीतिः उपपादनीया वर्तते भवतः कः क्लेशः इत्युक्ते भवान् मिथ्यात्वं स्वीकृत्यापि प्रातिभासिकस्थले यादृशं मिथ्यात्वं तादृशं मिथ्यात्वं न स्वीकरोति इति क्लेशः उपायद्वयम् अस्ति एकं तु घटपटादीनां सत्यत्वं स्वीक्रियतां यथा द्वैतिभिः स्वीक्रियते तदानीं विषयेन्द्रियसन्निकर्षाधीना व्यवस्था उपपादयितुं शक्यते अथवा शून्यवादिनः यथा सर्वस्य शून्यत्वम् इच्छन्ति सर्वं प्रातिभासिकम् इतिवत् तेषां व्यवहारः अस्ति तत्रापि तन्मतं वा स्वीक्रियताम् तदानीं क्लेशो नास्ति प्रातिभासिकस्थले विषयेन्द्रियसन्निकर्षाधीना व्यवस्था नास्ति तर्हि सर्वस्य प्रातिभासिकत्वं वा स्वीकर्तव्यं प्रतीत्युपपादनार्थं पश्यन्तु प्रतीतिरुपपादनीया चेत् किं कर्तव्यं विश्वस्य सत्यत्वं वा स्वीकर्तव्यं विश्वस्य तत्र शून्यवादिभिः यथा स्वीक्रियते सर्वं कल्पितमिति सर्वं प्रातिभासिकवत् प्रातिभासिकमिति पदं यद्यपि अस्माकं तथापि तत् अस्माकं पदम् उपयुज्य तेषां मतं मया वक्तुं प्रयासः क्रियते तत्र कुत्रापि विषयेन्द्रियसन्निकर्षाधीना व्यवस्था नास्ति इति वा स्वीक्रियताम् अथवा विश्वस्य सत्यत्वं वा स्वीक्रियताम् एतद्वय नूतना तृतीया प्रक्रिया किमर्थं कल्प्यते कुत्रचित् कल्पिते प्रतिभासमात्रशरीरत्वं स्वीक्रियते कुत्रचित् कल्पिते तन्नास्ति इति स्वीक्रियते कुत्रचित् कल्पिते विषयेन्द्रियसन्निकर्षाधीना व्यवस्था अङ्गीक्रियते व्यावहारिकस्थले प्रातिभासिकस्थले अपि कल्पितत्वं तु अस्ति किन्तु विषयेन्द्रियसन्निकर्षाधीना व्यवस्था नास्ति इदं किमर्थं क्रियते गौरवं खलु भवति इति पूर्वपक्षिणाम् आशयः अस्ति इदानीं पङ्क्तिशः तदर्थं ज्ञातुं प्रयत्नं कुर्मः ननु इयं प्रतिकर्म व्यवस्था नोपपद्यते इयं प्रतिज्ञा मुख्या प्रतिज्ञा इतः परं तस्य उपपादनम् अस्ति तथा हि स्वसन्निकृष्ट इन्द्रियजन्य स्वज्ञानात् पूर्वं घटादेः सत्त्वे प्रतीतिमात्र शरीरत्व व्याप्त काल्पनिकत्व अयोगः प्रतीतिमात्र शरीरत्व व्याप्यं वर्तते काल्पनिकत्वम् काल्पनिकत्वं प्रतीतिमात्र शरीरत्व व्याप्यम् इत्युक्ते कीदृशी व्याप्तिः विवक्षिता अस्ति यत्र यत्र काल्पनिकत्वं तत्र तत्र प्रतिभासमात्र शरीरत्वम् इयं व्याप्तिः यदि समीचीना तर्हि कल्पितत्वे प्रतीतिमात्र शरीरत्व व्याप्यत्वम् आयाति तर्हि प्रश्नः कः अस्ति स्वसन्निकृष्ट इन्द्रियजन्य स्वज्ञानात् प्राक् पूर्वम् इत्युक्ते स्वपदेन घटादिकं स्वीक्रियतां स्वं घटः स्वसन्निकृष्ट इन्द्रियं चक्षुरिन्द्रियं तज्जन्यं ज्ञानम् अयं घटः इति ज्ञानं तादृश ज्ञानोत्पत्तेः प्राक् घटादेः स्वत्वं त्वया अङ्गीकर्तव्यम् तदानीमेव विषयेन्द्रिय सन्निकर्ष अधीना व्यवस्था वक्तुं शक्यते तर्हि घटादीनां सत्वं ज्ञानोत्पत्तेः प्राक् घटादीनां सत्वम् अङ्गीक्रियते चेत् कः क्लेशः प्रतीतिमात्र शरीरत्व व्याप्त काल्पनिकत्व अयोगः घटस्य काल्पनिकत्वं वक्तुं न शक्यते कुतः वक्तुं न शक्यते व्यापकं नास्ति चेत् व्याप्यं न भवति वह्निर्नास्ति चेत् धूमोऽपि न भवति तद्वत् प्रतिभासमात्र शरीरत्वं नास्ति चेत् काल्पनिकत्वमपि न भवति घटादेः पूर्वं सत्वम् अङ्गीक्रियते चेदेव प्रतिकर्म व्यवस्था उपपादयितुं शक्यते घटादेः पूर्वं सत्वम् अङ्गीकृतं चेत् तस्य प्रतिभासमात्र शरीरत्वं नाङ्गीकृतम् इत्याशयः प्रतिभासमात्र शरीरत्वं न अङ्गीकृतं चेत्
तस्य काल्पनिकत्वम् अपि न अङ्गीकर्तुं शक्यते। तदानीं मध्ये अवान्तरशङ्का। न च काल्पनिकत्वविशेषः प्रातिभासिकत्वादिरेव तद्व्याप्तः। भोः, प्रतिभासमात्रशरीरत्वव्याप्यं काल्पनिकत्वसामान्यम् इति मास्तु, काल्पनिकत्वविशेषः तस्य नाम मया क्रियते प्रातिभासिकत्वं। तर्हि किं स्यात्? यत्र प्रातिभासिकत्वं तत्र प्रतिभासमात्रशरीरत्वम्। इयं व्याप्तिः समीचीना। प्रकृते इयं व्याप्तिः समीचीना चेदपि घटस्थले क्लेशो नास्ति। कुतः? घटादीनां काल्पनिकत्वम् अस्माभिः इष्यते, किन्तु काल्पनिकत्वविशेषः प्रातिभासिकत्वं न इष्यते खलु। तर्हि प्रातिभासिकत्वम् एव प्रतिभासमात्रशरीरत्वव्याप्यं भवतु। प्रातिभासिकत्वञ्च किं काल्पनिकत्वविशेषः न तु काल्पनिकत्वसामान्यम्। इत्युक्ते सरलया भाषया वक्तव्यं चेत् कल्पितं द्विविधमिति स्वीक्रियताम्, प्रातिभासिकं व्यावहारिकं च। प्रातिभासिकं चेत् प्रतिभासमात्रशरीरं भवेदिति, व्यावहारिकस्थले तथा नियमो मास्तु इति मध्ये एका शङ्का। न च काल्पनिकत्वविशेषः प्रातिभासिकत्वादिरेव तद्व्याप्तः इति न च। कुतः? गौरवात्। गौरवं किं भवति इत्युक्ते व्याप्तिद्वयं कल्पनीयं। व्यावहारिकस्थले अन्या व्याप्तिः, प्रातिभासिकस्थले अन्या व्याप्तिः। तर्हि व्याप्तिद्वयं किमर्थं कल्पनीयं? काल्पनिकं द्विविधमिति किमर्थम्? एकेन काल्पनिकेन सर्वम् उपपादयितुं शक्यते चेत् काल्पनिकं द्विविधं, व्यावहारिकं प्रातिभासिकं च, अथवा काल्पनिकत्वं द्विविधं, व्यावहारिकत्वं प्रातिभासिकत्वं च इति किमर्थं स्वीकर्तव्यं? गौरवं खलु भवति इत्याशयः। न च काल्पनिकत्वविशेषः प्रातिभासिकत्वादिरेव तद्व्याप्तः गौरवात्। तदानीम् उच्यते, नाम सिद्धान्तिना मध्ये अवान्तरशङ्का कर्तुं शक्यते। गौरवं तिष्ठतु, किन्तु काल्पनिकत्वं द्विविधमित्युक्ते मया तत् प्रकारान्तरेण उच्यते। किं प्रकारान्तरम् इत्युक्ते, प्रतिभासमात्रशरीरत्वम् अस्ति चेत् काल्पनिकत्वम् अस्ति, सः तत् काल्पनिकत्वविशेषः प्रातिभासिकत्वादिः इति यथा स्वीकृतं, तद्वत् अन्यत् एकं काल्पनिकत्वं भवतु, तद् ज्ञाननिवर्त्यत्वं यत्र वर्तते तत्र अपि काल्पनिकत्वं भवति खलु। प्रतिभासमात्रशरीरत्वम् अस्ति चेदेव काल्पनिकत्वं भवेत् इति किमर्थं? ज्ञाननिवर्त्यत्वम् अस्ति चेदपि काल्पनिकत्वं भवति खलु। तर्हि घटादीनां प्रतिभासमात्रशरीरत्वं नास्ति चेदपि ज्ञाननिवर्त्यत्वम् अस्ति इति कृत्वा तस्य काल्पनिकत्वं भवतु इति मध्ये शङ्का कर्तुं शक्यते। तत्र पूर्वपक्षी समाधानं वदति, यदि एवं शङ्का क्रियते तर्हि मया एतदुपरि अपि आक्षेपः कर्तुं शक्यते। तर्हि घटादीनां प्रतिभासमात्रशरीरत्वं नास्ति चेत् तस्य ज्ञाननिवर्त्यत्वम् अपि मास्तु इति स्वीक्रियते। शुक्तिरूप्यादीनां ज्ञाननिवर्त्यत्वम् अस्ति, कुतः? प्रतिभासमात्रशरीरत्वं वर्तते इति कृत्वा। घटादीनां ज्ञाननिवर्त्यत्वम् अस्ति इति त्वया वक्तव्यं चेत् प्रतिभासमात्रशरीरत्वं स्वीकर्तव्यं। प्रतिभासमात्रशरीरत्वं नास्ति चेत् ज्ञाननिवर्त्यत्वमपि मास्तु इति तदुपरि अहम् आपादनं करिष्यामि इति पूर्वपक्षी अवान्तरशङ्कायाः समाधानं करोति। पश्यन्तु, पङ्क्तिः कीदृशी? न च प्रतीतिमात्रशरीरत्व अभावे अपि ज्ञाननिवर्त्यत्वादिना एव कल्पितत्वं भविष्यति। घटादीनां कल्पितत्वं वेदान्तिना वक्तव्यं। प्रतिभासमात्रशरीरत्वं नास्ति चेत् कल्पितत्वं वक्तुं शक्यते वा? वक्तुं शक्यते। ज्ञाननिवर्त्यत्वेन कल्पितत्वं भवतु, प्रतिभासमात्रशरीरत्वेनैव कल्पितत्वमिति को निर्बन्धः? घटादीनां कल्पितत्वं वक्तव्यमिति खलु आग्रहः। तर्हि ज्ञाननिवर्त्यत्वेन हेतुना कल्पितत्वं सिद्ध्यतु, प्रतिभासमात्रशरीरत्वं मास्तु। प्रतिभासमात्रशरीरत्व अभावेपि घटपटादेः ज्ञाननिवर्त्यत्वेन कल्पितत्वं भवतु इत्युक्ते तस्य खण्डनं करोति। इति न च। कुतः? प्रतीतिमात्रशरीरत्व अभावेन ज्ञाननिवर्त्यत्व अभावस्यापि आपाद्यत्वात् अहम् इदमपि आपादयामि। प्रतिभासमात्रशरीरत्वं नास्ति चेत् ज्ञाननिवर्त्यत्वमपि नास्ति इति पूर्वपक्षी मन्यते। तर्हि प्रतीतिः कथम् उपपादनीया इति एकः प्रश्नः अस्ति। तत्र पूर्वपक्षी सुहृद् भूत्वा अस्मान् उपदिशति। भवतः निकटे
तत्र मार्गद्वयं वर्तते। एकं तु मदीयं मार्गं स्वीकरोतु अथवा बौद्धैः यादृशः मार्गः स्वीकृतः तादृशः मार्गः स्वीक्रियताम्। किमर्थं तत्र नूतना एका प्रक्रिया स्वीक्रियते इति पूर्वपक्षी सुहृद् भूत्वा अस्मान् मार्गद्वयं प्रदर्शयति। प्रतीतिः उपपादनीया खलु, तत् इत्थम् उपपादयितुं शक्यते। प्रतीतेः विश्वसत्यत्वेन वा मिथ्यात्वेपि स्वप्नवत इंद्रिय सन्निकर्ष निरपेक्षतया वा उपपत्तेः। पश्यन्तु, मार्गद्वयमेव। कथमपि विषयेन्द्रिय सन्निकर्षाधीना व्यवस्था वक्तव्या चेत् मदीयं मार्गं स्वीकरोतु, घटपटादीनां सत्यत्वमेव स्वीकरोतु, तदानीं विषयेन्द्रिय सन्निकर्षाधीना व्यवस्था वक्तुं शक्यते। यदि घटपटादीनां कल्पितत्वमेव वक्तव्यं तर्हि विषयसन्निकर्षाधीनत्वं तज्ज्ञानस्य त्यज्यताम्। बौद्धैः यथा उच्यते सर्वं स्वप्नवत्, स्वप्नवदेव, तद् विषयेन्द्रिय सन्निकर्षाधीना व्यवस्था न उच्यतां तर्हि इति मार्गद्वयं भवतः निकटे वर्तते। प्रतीतेः विश्वसत्यत्वेन वा मिथ्यात्वेपि स्वप्नवद् इन्द्रिय सन्निकर्ष निरपेक्षतया वा उपपत्तेः। किन्तु अन्यः क्लेशः गच्छति। प्रातिभासिक पदार्थानां व्यावहारिक पदार्थानां च परस्परं वैलक्षण्यमपि अनुभूयते खलु। सर्वं स्वप्नवत् इति कथं? भवता उच्यते मिथ्यात्वं स्वीकर्तव्यं चेत् सर्वं स्वप्नवत् उपपाद्यतामिति, किन्तु सर्वं स्वप्नवत् इति कथं? किञ्चित् वैलक्षण्यम् अस्ति खलु। व्यावहारिकपदार्थानां दीर्घकालस्थायित्वं वर्तते, प्रातिभासिकपदार्थानां तु अत्यन्तं क्षणिकत्वमेव वर्तते। तर्हि किञ्चित् वैलक्षण्यमस्ति, तत् कथम् उपपादनीयम् इत्युक्ते तत्रापि उत्तरं वर्तते। पूर्वपक्षिणां निकटे एतादृशवैलक्षण्योपपादनाय किञ्चित् वर्तते। किम् इत्युक्ते व्यावहारिकप्रतीतिः वर्तते खलु, तत्र व्यावहारिकाः पदार्थाः अपि स्वप्नवदेव, किन्तु तत्र भ्रान्तेः दैर्घ्यं वर्तते, दीर्घकालं यावत् सा भ्रान्तिरनुवर्तते इति। प्रातिभासिकवस्तुविषयिणी भ्रान्तिः क्षणद्वयं तिष्ठति, झटिति बाधो भवति। व्यावहारिकघटपटादिविषयिणी प्रतीतिस्तु दीर्घकालम् अनुवर्तते इति। तर्हि कालदैर्घ्य अदैर्घ्याभ्याम् अथवा कालस्य अल्पत्वमादाय प्रातिभासिकत्वं, या भ्रान्तिः अल्पकालं तिष्ठति सा भ्रान्तिः प्रातिभासिकविषयिणी, या भ्रान्तिः दीर्घकालं यावत् तिष्ठति सा भ्रान्तिः तत्र व्यावहारिकत्व विषयिणी, व्यावहारिकविषयिणी इति व्यवस्था कर्तुं शक्यते। सर्वं स्वप्नवदेव, कुत्रापि विषयेन्द्रिय सन्निकर्ष अधीना व्यवस्था मास्तु इति वदिष्यति। पश्यन्तु, प्रतीतेः विश्वसत्यत्वेन वा मिथ्यात्वेपि स्वप्नादिवद् इन्द्रिय सन्निकर्ष निरपेक्षतया वा उपपत्तेः व्यावहारिकत्वस्यापि भ्रान्तिदैर्घ्यमात्रेण उपपत्तेश्च। घटपटादीनां व्यावहारिकत्वं वर्तते इति त्वया वक्तव्यं चेत् तद्विषयिणी भ्रान्तिः दीर्घकालं यावत् तिष्ठति इति उच्यताम्। प्रातिभासिकपदार्थविषयिणी भ्रान्तिः अल्पकालं तिष्ठति, व्यावहारिकघटपटादिविषयकज्ञानं दीर्घकालं तिष्ठति। तदर्थम् इन्द्रियसन्निकर्षाधीना व्यवस्था व्यावहारिकस्थले वर्तते, तन्निरपेक्षा व्यवस्था प्रातिभासिकस्थले वर्तते इति किमर्थं वक्तव्यम् इति सन्दर्भो वर्तते। सर्वं मिलित्वा पठामि, संगतिं स्मरन्तु, केन क्रमेण विचारश्चलति इति। ननु इयं प्रतिकर्मव्यवस्था न उपपद्यते। तथा हि स्वसन्निकृष्ट इन्द्रियजन्य स्वज्ञानात् पूर्वं घटादेः सत्त्वे प्रतीतिमात्र शरीरत्व व्याप्त काल्पनिकत्व अयोगः न च काल्पनिकत्व विशेषः प्रातिभासिकत्वादिरेव तद्व्याप्तः गौरवात्, न च प्रतीतिमात्र शरीरत्व अभावेपि ज्ञाननिवर्त्यत्वादिना एव कल्पितत्वं भविष्यति। प्रतीतिमात्र शरीरत्व अभावेन ज्ञाननिवर्त्यत्व अभावस्याप्यापाद्यत्वात् प्रतीतेः विश्वसत्यत्वेन वा मिथ्यात्वेपि स्वप्नवत इन्द्रियसन्निकर्ष निरपेक्षतया वा उपपत्तेः व्यावहारिकत्वस्यापि भ्रान्तिदैर्घ्यमात्रेण उपपत्तेश्च इति चेत् एतावत्पर्यन्तं पूर्वपक्षः। समाधानं किं? पूर्वोक्तरीत्या प्रतिभासमात्र शरीरत्वं कल्पितत्वं कल्पितत्वं तस्य व्याप्यमेव न भवति। यत्र यत्र कल्पितत्वं तत्र तत्र प्रतीतिमात्र शरीरत्वम् इति व्याप्तिर्नास्ति इति।
प्रश्नस्य मूलं किम् इदमेव एतादृशी व्याप्तिर्वर्तते यत्र यत्र कल्पितत्वं तत्र तत्र प्रतिभासमात्रशरीरत्वं तर्हि घटादीनां कल्पितत्वं त्वया वक्तव्यं चेत् प्रतिभासमात्रशरीरत्वं वक्तव्यं यदि घटादीनां प्रतिभासमात्रशरीरत्वं वर्तते तर्हि इन्द्रियसन्निकर्षाधीना व्यवस्था नास्ति अतः प्रतिकर्मव्यवस्था नोपपद्यते इति खलु प्रश्नस्य आशयः आसीत् तर्हि मूले कुठारः वक्तव्यः एतादृशी व्याप्तिर्नास्ति यत्र यत्र कल्पितत्वं तत्र तत्र प्रतिभासमात्र शरीरत्वम् इति व्याप्तिर्नास्ति कोऽर्थः प्रतिभासमात्र शरीरत्वस्य कल्पितत्वं व्याप्यं न भवति कुतो न भवति इत्युक्ते व्यभिचारः अस्ति कथं व्यभिचारः इत्युक्ते घटपटादौ एव व्यभिचारः वक्तुं शक्यते व्यभिचारः वक्तव्यः इत्यस्य कोऽर्थः प्रतिभासमात्र शरीरत्व अभावेपि कल्पितत्वम् अस्ति इति वक्तव्यम् प्रतिभासमात्र शरीरत्व अभावेपि कल्पितत्वम् अस्ति इति उच्यते चेत् वन्यभावेपि धूमः अस्ति इति उच्यते चेत् धूमः व्यभिचारी भविष्यति खलु तद्वत् प्रकृते व्यापकं नास्ति चेदपि व्याप्यमस्ति इति उच्यते चेत् व्याप्तिः भग्ना व्याप्तेर्व्यभिचारः आगतः तर्हि घटपटादौ एव व्यभिचारो भवति इति उच्यते तर्हि घटपटादीनां कल्पितत्वं प्रकारान्तरेण साधनीयं तत्र प्रतिभासमात्रशरीरत्वं नास्ति इत्यपि प्रकारान्तरेण साधनीयं तर्हि यत्र घटे कल्पितत्वं तु वर्तते प्रतिभासमात्रशरीरत्वं तु नास्ति साध्यं नास्ति हेतुरस्ति व्यापकं नास्ति व्याप्यमस्ति चेत् व्यभिचारः इति अत्र प्रदर्शनीयं तर्हि घटपटादीनां कल्पितत्वमस्ति प्रतिभासमात्रशरीरत्वं नास्ति इति कथम् उच्यते तदर्थम् अग्रिमपङ्क्तिः दृग्दृश्यसम्बन्धानुपपत्त्यादि सहकृत उक्तानुमानात् प्रपञ्चे कल्पितत्वे सिद्धे तावत्पर्यन्तम् एकः अंशः घटपटादि प्रपञ्चस्य कल्पितत्वं साधनीयं कथं साधनीयं दृश्यत्व हेतुक अनुमानेन साधनीयं दृश्यत्वेन हेतुना तत् सिद्ध्यति एतदनुमानबलात् सिद्ध्यति किन्तु एतदनुमानेपि तत्र व्यभिचारशङ्का क्रियते चेत् तद्वारणार्थम् अनुकूलः तर्को वर्तते वा इत्युक्ते वर्तते तदर्थमेव दृग्दृश्यसम्बन्धभङ्गः इति एकं प्रकरणं वर्तते अनुकूलतर्कस्य निरूपणार्थम् आरम्भः तस्मिन्नेव प्रकरणे तर्हि अनुकूलतर्को वर्तते दृग्दृश्यसम्बन्धानुपपत्तिरूप अनुकूलतर्कसहकृतम् इदम् अनुमानम् तर्हि एतादृश अनुकूलतर्कसहितं सचिवम् अनुकूलतर्कसचिवम् अनुमानमस्ति चेत् कल्पितत्वं मिथ्यात्वं सिद्ध्यति इदमेकं जातं घटपटादीनां मिथ्यात्वं सिद्धम् इतः परं प्रतिभासमात्रशरीरत्वं नास्ति इति वक्तव्यं तत् कथम् उच्यते प्रत्यभिज्ञाबलाच्च स्थायित्वे सिद्धे प्रत्यभिज्ञा वर्तते खलु यः घटः मया ह्यः दृष्टः तमेव घटम् अहम् अद्य पश्यामि इति प्रत्यभिज्ञापि वर्तते तर्हि प्रत्यभिज्ञाबलात् घटस्य स्थायित्वमपि सिद्ध्यति प्रतिभासमात्रशरीरत्वं न सिद्ध्यति तर्हि किं जातम् एकेन प्रमाणेन पूर्वोक्तमिथ्यात्वानुमानेन घटपटादीनां कल्पितत्वं सिद्धं प्रत्यभिज्ञाबलात् तस्य स्थिरत्वम् अपि सिद्धम् इत्युक्ते प्रतिभासमात्रशरीरत्वं नास्ति इति सिद्धं तर्हि प्रतिभासमात्रशरीरत्वं नास्ति चेदपि कल्पितत्वम् अस्ति इति मया प्रतिपादितं चेत् व्याप्तेः अत्रैव घटपटादौ एव व्यभिचारो जातः तर्हि तां व्याप्तिमादाय इयं प्रतिकर्मव्यवस्था नोपपद्यते इति प्रश्नः न कर्तव्यः इति पश्यन्तु कथमारम्भः प्रतीतिमात्रशरीरत्वस्य कल्पितत्वं न व्याप्यं दृग्दृश्यसम्बन्धानुपपत्त्यादि सहकृत उक्तानुमानात् प्रपञ्चे कल्पितत्वे सिद्धे प्रत्यभिज्ञाबलाच्च स्थायित्वे तत्रैव प्रपञ्चे एव व्यभिचारात् तदानीम् एका शङ्का कर्तुं शक्यते प्रत्यभिज्ञाबलात् स्थायित्वं सिद्ध्यति इति त्वया उच्यते शुक्तिरूप्येऽपि प्रत्यभिज्ञा वर्तते तत्र स्थायित्वं न स्वीकरोति वा इत्युक्ते यदेव शुक्तिरूप्यं मया ह्यः दृष्टं तदेव अद्यापि दृश्यते इति स्यात् कस्यचित् ज्ञानम् सेयं दीपज्वाला इत्यपि एका प्रत्यभिज्ञा वर्तते तार्किकैः उदाहृता सेयं दीपज्वाला इति वर्तते किन्तु वस्तुतः सा एका दीपज्वाला न तैलस्य क्षयो भवति इति ज्ञात्वा क्षयं दृष्ट्वा अनुमानेन अवगन्तुं शक्यते सा पूर्वं या आसीत् सा अन्या दीपज्वाला इदानीं तु अन्या दीपज्वाला किन्तु प्रत्यभिज्ञा वर्तते खलु तर्हि प्रत्यभिज्ञाबलात् स्थैर्यं वर्तते स्थैर्यं स्वीकर्तव्यम् इति किमर्थम् प्रत्यभिज्ञा भ्रान्तिर्भवतु
यया प्रत्यभिज्ञया स्थिरत्वं सिद्ध्यति इति त्वया उच्यते सा प्रत्यभिज्ञा यदि भ्रान्तिः तर्हि स्थिरत्वं सिद्ध्यति वा इति एकः आक्षेपः पूर्वपक्षिणा कर्तुं शक्यते। शुक्तिरूप्यविषयिणी काचित् प्रत्यभिज्ञा वर्तते चेत् शुक्तिरूप्यं स्थिरम् इति स्वीकर्तुं शक्यते वा? नैव। तत्र प्रतिभासमात्रशरीरत्वं वर्तते। तादृशस्थले प्रत्यभिज्ञा भ्रान्तिः इति खलु उच्यते। तर्हि प्रकृतेऽपि घटस्य प्रत्यभिज्ञाबलात् स्थायित्वं सिद्ध्यति इति किमर्थं? शुक्तिरूप्यविषयकप्रत्यभिज्ञा यथा भ्रान्तिः तद्वद् घटविषयकप्रत्यभिज्ञा अपि भ्रान्तिर्भवतु इति शङ्का कर्तुः आशयः। तत्र समाधानमुच्यते तर्हि एकं प्रकारान्तरं वर्तते। प्रत्यभिज्ञा भ्रान्तिर्न वा घटः स्थिरो न वा इति ज्ञातुं प्रकारान्तरं वर्तते। किं तत् प्रकारान्तरम् इत्युक्ते परीक्षा क्रियताम्। परीक्षा इत्युक्ते सजातीय संवादः, विजातीय संवादः, विसंवाद अभावः, एतत् सर्वं परीक्षा इति पूर्वस्मिन् इत्युक्ते बहुत्र आगतमस्ति। इदं प्राक्तनप्रकरणेषु परीक्षया निर्णयः क्रियताम्, परीक्षा च एतादृशी इति आगतमस्ति। परीक्षा च सजातीय विजातीय संवाद विसंवाद अभाव रूपा इत्यादि वाक्यं वर्तते। तर्हि अत्रापि परीक्षा क्रियताम्। शुक्तिरूप्यस्थले प्रत्यभिज्ञा वर्तते, आपणस्थ रजत विषयिणी प्रत्यभिज्ञा वर्तते, गत्वा परीक्षा क्रियताम्। परीक्षया अवगन्तुं शक्यते खलु आपणस्थं रजतं स्थिरं, शुक्तिरूप्यं तु न स्थिरम् इति अवगन्तुं शक्यते। तर्हि परीक्षया निश्चेतव्यं का प्रत्यभिज्ञा भ्रान्तिः, का प्रत्यभिज्ञा प्रमाणम् इति। तर्हि घटविषयक व्यावहारिक घटविषयिणी या प्रत्यभिज्ञा वर्तते सा प्रमाणं। तर्हि तया प्रत्यभिज्ञया घटस्य स्थिरत्वं सिद्ध्यति। रूप्यविषयिणी प्रत्यभिज्ञा तु भ्रान्तिरेव। तत्तु कथं निर्णेतव्यं? परीक्षया निर्णेतव्यम् इति उच्यते। पश्यन्तु इदानीं किं जातं? संगतिं स्मरन्तु। प्रत्यभिज्ञाबलात् घटपटादीनां स्थायित्वं सिद्ध्यति इति उक्तं, तदुपरि प्रश्नः न च शुक्तिरूप्यादि प्रत्यभिज्ञा साम्यं प्रकृत प्रत्यभिज्ञायाः इति। शुक्तिरूप्ये प्रत्यभिज्ञा वर्तते, घटेऽपि प्रत्यभिज्ञा वर्तते, द्वयोः प्रत्यभिज्ञयोः साम्यमेव वर्तते। शुक्तिरूप्य प्रत्यभिज्ञा वर्तते इति कृत्वा प्रत्यभिज्ञा बलात् शुक्तिरूप्यं स्थिरम् इति स्वीक्रियते वा? न स्वीक्रियते। तादृशस्थले प्रत्यभिज्ञा भ्रान्तिरिति उच्यते। तर्हि अत्रापि घटविषयिणी प्रत्यभिज्ञा भ्रान्तिः इति कुतो न उच्यते इति प्रश्नः। इति न च वाच्यम्। कुतः? प्रतीत्यविशेषेऽपि इत्युक्ते सम्यक् प्रत्यभिज्ञात्वम् उभयत्र अस्ति। रूप्यविषयिणी अपि प्रत्यभिज्ञा वर्तते, घटविषयिणी अपि प्रत्यभिज्ञा वर्तते, उभयत्र प्रत्यभिज्ञात्वं वर्तते। प्रतीत्यविशेषेऽपि वणिग्वीथीस्थ शुक्तिरूप्ययोः परीक्षितत्व अपरीक्षितत्वाभ्यां स्थायित्व अस्थायित्व रूप विशेष संभवात्। भोः परीक्षया एव ज्ञातुं शक्यते तत्र आपणस्थं यत् रजतं वर्तते तत्तु स्थिरं, शुक्तिकायां यत् रजतं प्रतीयते तत्तु क्षणिकम् इति परीक्षया अवगन्तुं शक्यते। प्रत्यभिज्ञात्वम् उभयत्र वर्तते चेदपि का प्रत्यभिज्ञा प्रमाणं, का प्रत्यभिज्ञा भ्रान्ति इति एवं परीक्षया निर्णयः क्रियताम् इति जातम्। अयमेकः विचारः समाप्तः। इतः परं तथापि इति अन्यः एव प्रश्नः, तत् पूर्वेण सह कोऽपि सम्बन्धः नास्ति। कः प्रश्नः? तथापि वा परोक्षवृत्तेरिव अपरोक्षवृत्तेरपि प्रकाशकत्वम् अस्तु। प्रकाशत्वम् इत्यपि सम्यक्, किन्तु अस्मद् आचार्यैः प्रकाशकत्वम् अस्तु इति पाठस्य शोधनं कृतम्। इदानीं कः प्रश्नः इत्युक्ते पश्यन्तु, अन्यः एव प्रश्नः अस्ति। वृत्तेरेव प्रकाशकत्वम् अस्तु, वृत्त्युपरक्तचैतन्यस्य प्रकाशकत्वम् इति किमर्थम् इति प्रश्नः। वृत्तेरेव प्रकाशकत्वम् अस्तु, वृत्त्युपहितचैतन्यस्य प्रकाशकत्वम् इति कुतः इति प्रश्नः। तत्र दृष्टान्तः कः इत्युक्ते परोक्षस्थले वृत्तेरेव प्रकाशकत्वं स्वीकृतं खलु, तर्हि अपरोक्षस्थले वृत्त्यवच्छिन्न चैतन्यस्य प्रकाशकत्वम् इति कुतः? अपरोक्षस्थले अपि वृत्तेरेव प्रकाशकत्वम् अस्तु इति न्यायामृतकाराणां प्रश्नः। किन्तु अत्र दृष्टान्तः असिद्धः वर्तते। परोक्षस्थले यथा वृत्तेः प्रकाशकत्वं
तद्वत् अपरोक्षस्थलेऽपि वृत्तेः प्रकाशकत्वं भवतु इति वदन्ति खलु। दृष्टान्तः एव समीचीनो नास्ति। परोक्षस्थले वृत्तेः प्रकाशकत्वम् इति वेदान्तिना कदा उक्तं? परोक्षस्थलेऽपि चैतन्यमेव प्रकाशकम् इत्येव खलु। वृत्तेः तत्र विषयदेशं प्रति निर्गमनं नास्ति इति केवलं, किन्तु वृत्तिः अत्र अन्तः एव वृत्तेः समुल्लासो भवति, किन्तु वृत्तिः प्रकाशिका इति कदापि न उक्तं। वृत्त्यवच्छिन्न चैतन्यमेव तत्रापि प्रकाशकम् इत्येव स्वीकृतमस्ति। अतः दृष्टान्तः एव असिद्धः इति उत्तरम्। तथापि वा परोक्षवृत्तेः इव अपरोक्षवृत्तेरपि प्रकाशकत्वमस्तु, किं तदुपरक्तचैतन्येन? तदुपरक्तचैतन्यस्य प्रकाशकत्वमिति कुतः इति। तदुपरक्तचैतन्यस्य प्रकाशकत्वमिति किमर्थं? वृत्तेरेव अपरोक्षवृत्तिर्वर्तते खलु, वृत्तेरेव प्रकाशकत्वमस्तु इति प्रश्नः। तत्र आदौ इदमुच्यते, प्रथमा युक्तिः, परोक्षस्थले वृत्तेः प्रकाशकत्वम् इति त्वया यद् स्वीकृतं तद् अशुद्धं, वेदान्तिभिः तथा न उक्तमस्ति। परोक्षस्थलेऽपि वृत्त्युपरक्तचैतन्यस्यैव प्रकाशकत्वम् इत्येव नियमः। कुत्र गतम् इति चेन्न परोक्षस्थलेऽपि परोक्षवृत्त्युपरक्तचैतन्यस्यैव प्रकाशकत्वात्। आचार्य, तृतीय पक्षे यस्मिन् अभेद अभिव्यक्तिः प्रकाशकत्वं प्रयोजकं, तत्र विषय प्रकाशकः विषयावच्छिन्न चैतन्यम् अस्माभिः अङ्गीकृतः। अधुना परोक्षवृत्तौ विषय अवच्छिन्न चैतन्य तु प्रकाशकं न अंगीकृतः, किन्तु वृत्ति अवच्छिन्न चैतन्यम् अंगीकृतः। तथा नास्ति। परोक्षस्थले विषयावच्छेदेन आवरणभङ्गः नास्त्येव। अज्ञानं तावद्विविधम्। विषयावच्छेदेन आवारकं, प्रमात्रवच्छेदेन आवारकं। परोक्षस्थले विषयावच्छेदेन आवरणभङ्गो नास्ति, प्रमात्रवच्छेदेन एव आवरणभङ्गो वर्तते इति कृत्वा अहं जानामि इत्येव व्यवहारः, पश्यामि वा शृणोमि वा इति अहं साक्षात् करोमि इति व्यवहारो नास्ति परोक्षस्थले। प्रमात्रवच्छेदेन अज्ञानस्य निवृत्तिरस्ति। अतः वह्निः ज्ञायते, पर्वतो वह्निमान् इति ज्ञायते। वह्नेः स्वरूपं किं, कियता अंशेन वर्तते, कीदृशः वह्निः इति सर्वं न ज्ञातुं शक्यते। विषयावच्छेदेन आवरणभङ्गो नास्ति, प्रमात्रवच्छेदेन एव आवरणभङ्गः। इदं सर्वम् अग्रे अस्ति एव। परोक्षस्थले किं वैलक्षण्यं, प्रत्यक्षस्थले किं वैलक्षण्यम्, इदं सर्वम् अस्ति एव अग्रे। हाँ, तर्हि अस्माकं प्रश्नः कः आसीत्? प्रश्नः कः आसीत्? परोक्षस्थले वृत्तेः प्रकाशकत्वं स्वीकृतं, तद्वत् अपरोक्षस्थलेऽपि वृत्तेः एव प्रकाशकत्वं भवतु, वृत्त्युपरक्तचैतन्यस्य प्रकाशकत्वं मास्तु इति। समाधानं किं? भोः, परोक्षस्थलेऽपि वृत्तेः प्रकाशकत्वं मया नाङ्गीकृतं, वृत्त्युपरक्तचैतन्यस्यैव प्रकाशकत्वं मया अङ्गीकृतम् इति। तर्हि इदानीं किम्? एतदुपरि प्रश्नः। तर्हि परोक्षस्थले अपि वृत्त्युपरक्तचैतन्यस्यैव प्रकाशकत्वं। पश्यन्तु, परोक्षस्थलेऽपि वृत्त्युपरक्तचैतन्यस्यैव प्रकाशकत्वं। तच्च चैतन्यं कीदृशं? यच्छाक्षात् अपरोक्षात् ब्रह्म इति कृत्वा चैतन्यं सर्वदा अपरोक्षरूपमेव। चैतन्यं यत्किमपि भवतु तच्चैतन्यं सर्वदा अपरोक्षरूपमेव। इदानीं किं जातम्? अपरोक्षचैतन्यसम्बन्धः विषये आगतः खलु। अपरोक्षचैतन्यसम्बन्धः विषये आगतः इति कृत्वा परोक्षस्थलेऽपि विषयस्य आपरोक्ष्यं स्यात् इति एकम् आपादनं न्यायामृतकारैः क्रियते। अथ तत्रापि अपरोक्षैकरसचैतन्य उपरागे विषय आपरोक्ष्य प्रसंगः। तत्रापि इत्युक्ते परोक्षस्थले अपि वृत्त्युपरक्तचैतन्यस्यैव प्रकाशकत्वम् इति त्वया स्वीक्रियते चेत् तत्र चैतन्यं कीदृशं? तत्रापि अपरोक्षं, चैतन्यस्य अपरोक्षत्वं स्वभावः। तर्हि अपरोक्षैकरसचैतन्य उपरागः विषयेण सह वर्तते न वा? वर्तते। अतः विषयस्यापि अपरोक्षत्वं स्यात् इति न्यायामृतकाराणां प्रश्नः। तत्र एकं फुल् स्टाप् अपेक्षितम्, अस्माकं पुस्तके नास्ति इति कृत्वा अहं वदामि। अथ तत्रापि अपरोक्षैकरसचैतन्य उपरागे, चैतन्यसम्बन्धे, उपरागः सम्बन्धः, अपरोक्षैकरसचैतन्योपरागे विषयापरोक्ष्यप्रसङ्गः न
कुतः विषय चैतन्य अभिव्यक्तावेव विषयस्य अपरोक्ष्यम् भोः विषयः विषयावच्छिन्न चैतन्य अध्यस्तः खलु देन् तेन सह अभेदाभिव्यक्तिः जाता वा अस्य अन्तःकरणावच्छिन्न चैतन्यस्य नैव जाता तर्हि कथं त्वया इदम् आपादयितुं शक्यते न च परोक्षस्थले तदस्ति परोक्षस्थले विषयावच्छेदेन चैतन्याभिव्यक्तिर्न जाता प्रमात्र चैतन्यस्य विषयावच्छिन्न चैतन्याभेदः न सम्पादितः वर्तते तर्हि विषयावच्छिन्नं चैतन्यं विषयं भासयद् वर्तते चेदपि प्रमात्रा तु तन्न ज्ञातुं शक्यते इति स्थितिः न च परोक्षस्थले तदस्ति कुतः नास्ति विषयेन्द्रियसन्निकर्ष अभावेन विषयपर्यन्तं वृत्तेः अगमनात् अंतरेव धी समुल्लासात् भोः वृत्तिः अत्रैव वर्तते वृत्तेस्तत्र गमनं नैव जातं वृत्तिः तत्र न गता चेत् वृत्त्यवच्छिन्नं चैतन्यं वा प्रमात्र चैतन्यं वा विषयदेशे नास्त्येव तर्हि विषयावच्छेदेन आवरणभङ्गो न जातः तत्र किं विषयावच्छिन्नं चैतन्यं विषयं प्रकाशयद्वर्तते तावता जीवस्य किम् आगतं किमपि नागतं जीवेन ज्ञातव्यं चेत् जीवे अध्यस्तः भवेत् विषयः तर्हि यावत्पर्यन्तं विषयावच्छिन्न चैतन्याभिन्नत्वं जीवचैतन्यस्य न भवति तावत्पर्यन्तं जीवचैतन्यं विषयस्य प्रकाशकम् इति वक्तुं न शक्यते अयं प्रश्नः तत्र वाट्सप् मध्ये अपि मया दृष्टः वाट्सप् मध्ये ये प्रश्नाः स्थापिताः तत्र अयं प्रश्नः मया दृष्टः अस्मिन् पक्षे अविद्या कस्य आवरणं करोति जीवचैतन्यम् अनावृतम् अस्ति ब्रह्मचैतन्यं सर्वम् उपादानतया अवभासयति एव इति ब्रह्मचैतन्यं सर्वम् अवभासयति इत्युक्ते अयमर्थो न जीवः ब्रह्मचैतन्यम् एकं सर्वम् अवभासयति इत्यस्य पश्यन्तु अत्र अवभासः इत्युक्ते यद्यपि प्रकाशपदेन व्यवह्रियते अस्माभिः तथापि अयं प्रकाशः भौतिकप्रकाशः न भौतिकं तेजः नास्ति ब्रह्मचैतन्यमेकं टॉर्च गृहीत्वा सर्वं प्रकाशयति वयं दूरे स्थित्वापि सर्वं पश्यामः इति अर्थो नास्ति ब्रह्मचैतन्यं सर्वं प्रकाशयति इत्युक्ते ब्रह्मचैतन्यं जानाति इत्यर्थः जीवस्य ज्ञानार्थं तु अवभासकचैतन्येन सह अभेदो वक्तव्यः एव यावत्पर्यन्तं जीवस्य अवभासकचैतन्येन सह अभेदो नास्ति तावत्पर्यन्तं जीवस्य प्रकाशो न भवति ब्रह्मचैतन्यं सर्वं प्रकाशयति इत्यस्य ब्रह्मचैतन्यं सर्वं जानाति ब्रह्मचैतन्यं सर्वज्ञं भवति इति आशयः जीवेन अपि तत् सर्वं ज्ञातव्यं चेत् जीवेन अपि विषयः ज्ञातव्यः चेत् विषयः यस्मिन् चैतन्ये अध्यस्तो वर्तते तेन चैतन्येन सह जीवचैतन्यस्य अभेदो भवेत् तदर्थं वृत्तेः तत्र गमनमपेक्षितं वृत्तिस्तत्र गता चेत् वृत्त्यवच्छिन्नं चैतन्यम् अन्तःकरणावच्छिन्नं चैतन्यं विषयचैतन्यम् एकदेशस्थं भवति अनन्तरं विषयचैतन्ये विषयः अध्यस्तः इति यथा व्यवह्रियते तद्वद् विषयः प्रमातरि अध्यस्तः इति व्यवहर्तुं शक्यते तदानीमेव जीवो जानाति अस्य अयमर्थो न ब्रह्मचैतन्यं सर्वं भासयति इत्युक्ते वयं सर्वं पश्यामः चेत् सर्वं वयमपि सर्वज्ञाः भवेम तथा नास्ति किन्तु मम प्रश्नः प्रथमे पक्षे आसीत् यत् प्रथमे पक्षे अविद्या उपहित जीव चैतन्य अनावृतम अस्माभिः अंगीकृतं प्रथमे पक्षे जीव चैतन्यम् अनावृतम् इत्यस्य कोऽर्थः जीव चैतन्ये यद् अध्यस्तं तत् वृत्तिं तद् सर्वदा अपि भासते इत्येतावानेव अर्थः जीव चैतन्यम् अनावृतम् इत्यस्य जीव चैतन्ये यत् अध्यस्तं तत् सर्वदा भासते इत्यर्थः किन्तु यदि ब्रह्म चैतन्यम् आवृतम् अस्ति तर्हि जीव चैतन्यं कथम अनावृतं भवेत् इत्युक्ते ब्रह्म चैतन्यम् आवृतम् अस्ति अविद्यया एवं अविद्या उपहित चैतन्यम् अनावृतं भवेत् कस्मिंश्चित् प्रकारे कुतो न भवेत् कः क्लेशः तत्र ब्रह्म चैतन्यम् आवृतम् अस्ति एवं अविद्या उपहित चैतन्यं सः अपि आवृतमेव भवेत् न कुतः कुतः तदुच्यताम् इदानीं ब्रह्मचैतन्यमपि आवृतं वर्तते इत्युक्ते ब्रह्म किमपि न जानाति इति न अर्थः आच्छादकं वर्तते अहमेव न जानामि ब्रह्म तु सर्वं जानाति ब्रह्मणि अध्यस्थं ब्रह्मणा भास्यते एव इदानीं क्लेशः कः इत्युक्ते ब्रह्मणा भास्यते इत्युक्ते ब्रह्मणा भास्यते वयं पश्यामः इति अर्थो न ब्रह्मणा भास्यते इत्युक्ते ब्रह्मैव जानाति अस्माभिः ज्ञातव्यं चेत् तद् मयि अध्यस्थं भवेत् तदानीमेव अहं ज्ञातुं शक्नोमि तत्र कोऽपि क्लेशो नास्ति
अन्यः अपि एकः प्रश्नः तत्र अस्ति। अविद्योपाधिकचैतन्यस्य कथम् उपादानत्वं न भवेत्? अविद्यायाः उपादानत्वे तस्या एव उपाधित्वेन जीवस्य उपादानता तु भवेदेव इति। हम्म। इदानीम् हाँ, अयम् अयमपि बालबोध बालबोधिनी पुस्तके एवं इदं लिखितं यत् एवं अनावृत जीव चैतन्यस्य अनुपादानकत्वेन असंगत्वं, सम्यक् सम्यक्। ब्रह्म चैतन्यस्य उपादानकत्वेन असंगत्वं नास्ति एवं वक्तुं शक्यते। न पश्यन्तु पश्यन्तु, साक्षात् सा विवरणपङ्क्तिरेव। भवन्तः हाँ, यां पङ्क्तिं लिखितवन्तः सा पङ्क्तिः विवरणे एव वर्तते। ब्रह्मचैतन्यं सर्वोपादानतया सर्वतादात्म्यापन्नं सत् स्वसंसृष्टं सर्वम् अवभासयति। हाँ, अत्रापि अवभासयति इत्युक्ते अन्येषां कृते अवभासयति इति न अर्थः, स्वयं जानाति इत्येतावानेव अर्थः, न जीवचैतन्यं। यतो हि तस्याः अविद्योपाधिकतया सर्वगतत्वेपि, यद्यपि जीवचैतन्यं सर्वगतं किन्तु जीवचैतन्यम् उपादानं न। तर्हि उपादानत्वप्रयुक्तः यः तादात्म्यसम्बन्धः सः जीवचैतन्यस्य नास्ति। सर्वगतत्वप्रयुक्तः सर्वगतत्वप्रयोजकः यः सम्बन्धः सः अस्ति, हम्म। उपादानत्वप्रयोजकः यः सम्बन्धः सः नास्ति। तद्मया तद्दिने कक्षायाम् उक्तमासीत्। किन्तु इदानीं किन्तु सर्वगतत्वम् अविद्यया एव प्रयुक्तम्। एवं अविद्या उपादानम् अस्ति। अविद्यापरिणाम्युपादानमस्ति। स एव सः प्रयोजकः जीवे वर्तते एव, जीवस्य अपि उपादानत्वं तु भवेत् एव। पश्यन्तु, अयं प्रश्नः कीदृशः इति एकमहम् उदाहरणं ददामि। एतादृशस्य प्रश्नस्य तत्र जातिः इति नाम अस्ति। असदुत्तरं जातिः इत्युक्ते भवतां प्रश्नः कः इत्युक्ते अविद्यायाः उपादानत्वम् अस्ति चेत् अविद्योपाधिकस्यापि उपादानत्वं भवेत् इति खलु। अहम् एकं प्रकारान्तरेण प्रश्नं करोमि, समीचीनः प्रश्नः वा इति पश्यन्तु। घटावच्छिन्नः आकाशः इति, घटाकाशः इति व्यवह्रियते खलु। घटोपहितः आकाशः, घटस्य पृथिवीत्वम् अस्ति चेत् आकाशस्यापि पृथिवीत्वं भवेत्। सम्यक् भवति वा प्रश्नः? प्रश्नः सम्यक् नास्ति। को कुतः भेदः? उपाधेः उपहित कोटौ प्रवेशः नास्ति तद्वदेव तत्कारणात्। अत्रापि। किन्तु सर्वगतत्वं यदा वयं हा, तर्हि तस्यापि समाधानं। वदामः, कश्चित् धर्मः अनुवर्तते इति खलु वक्तव्यम्। यत् अविद्यायाः सर्वगतत्वम् अस्ति इति कृत्वा जीवस्यापि सर्वगतत्वम् अस्ति। तद्वदेव घटस्य यत् परिमाणं तदेव घटाकाशस्यापि परिमाणम्। उपादानत्वं भवेत् इति कुतः? किन्तु वयम् एकः धर्मः स्वीकुर्मः, अन्यः धर्मः न स्वीकुर्मः। हा, अत एव मया उच्यते। तर्हि घटस्य पृथिवीत्वम् अस्ति चेत् घटाकाशस्यापि पृथिवीत्वं भवति वा इति प्रश्नः यथा तद्वदेव अयं प्रश्नः अस्ति। तत्रापि एकः धर्मः स्वीकृतः खलु। घटस्य यत् परिमाणं तदेव घटाकाशस्यापि परिमाणं, किन्तु घटस्य यत् पृथिवीत्वं तत्तु आकाशस्य नास्ति। किं कर्तुं शक्यते? अतः तादृशस्थले फलबलकल्प्यस्वभावः एव यद् अनुवर्तते इति दृश्यते तदेव स्वीकर्तव्यम्। इदानीम् अविद्यास्थले का स्थितिः इत्युक्ते अस्माभिः वक्तुं न शक्यते। इदम् अस्माभिः प्रत्यक्षीकृतम् इति वक्तुं न शक्यते। अतः तत्र शास्त्रमेव प्रमाणमिति स्वीकर्तव्यं। किञ्च अयं पक्षभेदः खलु। जीवस्य उपादानत्वम् इत्यपि एकः पक्षः अस्ति। अस्मिन् पक्षे जीवः उपादानं न इति पक्षेपि सर्वं व्यवस्थापनीयं न वा? तदर्थं यत्नः। जीवस्य उपादानत्वम् अस्ति, सङ्गित्वम् अस्ति इति पक्षे प्रक्रियान्तरं। जीवस्य उपादानत्वं न इति यः पक्षः, तस्मिन् पक्षे कथं समाधानम् इत्येव तत्र आशयः। किञ्च यथा मया पूर्वमुक्तं, न्यायामृतकारैरपि एकं पक्षमादाय दूषणं न कृतमस्ति। तैः ग्रन्थरचना कथं कृता अस्ति? प्राचीनाः सर्वे वेदान्तग्रन्थाः दृष्टाः। तत्र या प्रक्रिया वर्तते प्रतिकर्मव्यवस्थोपपादनाय, सर्वापि प्रक्रिया अत्र आनीता वर्तते। सर्वेषु पक्षेषु दूषणं कृतं, केनचित् क्रमेण कृतमित्यपि नास्ति। अतः सिद्धिकारैः आदौ पक्षत्रयमस्ति इति विविच्य दर्शयित्वा अनन्तरं न्यायामृत अनुसारेण प्रश्नानां समाधानम् उक्तम्। इदानीं यः मध्ये प्रश्नः आगतः सः तु इत्युक्ते किं विषयपर्यन्तं वृत्तेः गमनं
तत्र अभेदाभिव्यक्तिपक्षमादाय सः प्रश्नः तत् समाधानं च वर्तते। पुनः अग्रे पश्यामः चेत् पुनः सम्बन्धार्थावृत्तिः इति पक्षं प्रति प्रवेशः अस्ति। अतः सङ्गतिः कापि नास्ति, येन क्रमेण प्रश्नः तेन क्रमेण तां तां प्रक्रियाम् आदाय उत्तरं वर्तते। पश्यन्तु किं जातं। भेदः परोक्षस्थले अपरोक्षस्थले च कः भेदः इति सम्यक् ज्ञातव्यम्। परोक्षस्थले अन्तरेव धीसमुल्लासो वर्तते, अपरोक्षस्थले तु वृत्तेः विषयदेशपर्यन्तं निर्गमनं वर्तते। विषयदेशपर्यन्तं गमनस्य का अपेक्षा इति पुनः अग्रे सः प्रश्नं करोत्येव। इदानीं तु पृष्टस्य प्रश्नस्य इदं समाधानं। तत्र अभेदाभिव्यक्तिः अपेक्षिता चेत् विषयचैतन्यं विषयं भासयद्वर्तते। सः विषयः जीवेनापि ज्ञातव्यः चेत् जीवस्य तेन चैतन्येन सह अभेदः अभिव्यज्येत। सः कदा अभिव्यज्यते इत्युक्ते वृत्तेः विषयपर्यन्तं गमनम् अस्ति चेदेव। परोक्षस्थले तन्नास्ति, अतः परोक्षस्थले अपि अपरोक्षत्वं स्यात् इत्यादि आपादनं न कर्तुं शक्यते। अथ तत्रापि अपरोक्ष एकरसचैतन्य उपरागे विषयापरोक्ष्य प्रसंगः न। विषय चैतन्य अभिव्यक्तावेव विषयस्य आपरोक्ष्यम्। इदमेव परिभाषायां प्रमात्र भिन्नत्वम् इत्यादि पदेन उक्तम्। न च परोक्षस्थले तदस्ति। विषयेन्द्रिय सन्निकर्षाभावेन विषयपर्यन्तं वृत्तेः अगमनात् अन्तरेव धीसमुल्लासात्। अपरोक्षस्थले तु प्रमातृचैतन्याभेदाभिव्यक्त अधिष्ठान चैतन्योपरागः विषये अस्ति। तत्र विषयस्य कर्मकारकत्वात्। इदं किमर्थम् उक्तम् इत्युक्ते अग्रिमस्य प्रश्नस्य अत्र बीजम्। अपरोक्षस्थले विषयस्य कर्मकारकत्वं वर्तते, परोक्षस्थले तु कर्मकारकत्वं नास्ति। कोऽर्थः कर्मकारकत्वम् इत्युक्ते पश्यन्तु, परोक्षस्थलेपि घटं जानामि इत्यादि व्यवहारः कर्तुं शक्यते। तत्र घटस्य कर्मत्वमेव, किन्तु अत्र कर्मकारकत्वं नास्ति परोक्षस्थले। विषयस्य परोक्षज्ञानं प्रति जनकत्वं नास्ति खलु, कारकत्वं नाम जनकत्वं तन्नास्ति। घटं जानामि इत्यत्र घटस्य कर्मत्वं वर्तते, किन्तु इदं गौणं, न मुख्यं कर्मकारकत्वम्। अपरोक्षस्थले तु विषयस्य कर्मकारकत्वं वर्तते। अपरोक्षस्थले विषयः तत्र ज्ञानस्य जनकः इति। तदानीमेकः प्रश्नः प्रकारान्तरेण। इदानीं तु विषयस्य कर्मकारकत्वात् इति एकम् अग्रिमस्य विचारस्य कृते बीजं समर्पितम् अस्ति। एतद् उपजीव्य अग्रे प्रश्नाः क्रियन्ते इति स्थितिः। इदानीं कः प्रश्नः इत्युक्ते न च वृत्तिगतविशेषाद् अपरोक्ष्यत्वं। वृत्तौ एव अपरोक्षत्वम् इति कश्चित् विशेषो भवतु। वृत्तेः तत्र विषयदेशपर्यन्तं गमनादिकं किमर्थं? कस्याञ्चित् वृत्तौ अपरोक्षत्वम् इति धर्मो भवतु, कस्याञ्चित् वृत्तौ परोक्षत्वम् इति धर्मो भवतु इति स्वीकर्तुं शक्यते खलु। परोक्षापरोक्षव्यवस्था उपपादनीया। तदर्थं काचित् वृत्तिः अन्तरेव उदेति, काचित् वृत्तिस्तु विषयदेशपर्यन्तं गच्छति इत्यादि प्रक्रिया किमर्थं? वृत्तौ एव परोक्षत्वं वा अपरोक्षत्वं वा इति कश्चित् विशेषः कल्प्यताम् इति एकः प्रश्नः। न च वृत्तिगतविशेषाद् अपरोक्ष्यत्वम् आपरोक्ष्यं, वृत्तिगतविशेषाद् आपरोक्ष्यं न। कुतः? तत्र विकल्पः क्रियते। वृत्तौ विशेषः अस्ति इत्युक्ते सः विषयप्रयुक्तः अस्ति चेत् सम्यक्। विषयप्रयुक्तः विशेषः वृत्तौ अस्ति चेत् सम्यक्। जातिकृतः विशेषः वृत्तौ न भवितुम् अर्हति इति उच्यते। न च वृत्तिगतविशेषाद् अपरोक्ष्यं तत्र हि, तत्र इत्युक्ते वृत्तौ, तत्र हि विशेषः विषयकृतश्चेत् ओम् इति ब्रूमः। विषयप्रयुक्तः कश्चित् विशेषः वृत्तौ अस्ति इत्युक्ते सम्यक्। इदम् अस्माकमेव मतम्। परोक्षापरोक्षस्थलवैलक्षण्य सम्पादनाय कश्चित् विशेषः वृत्तौ वक्तव्यः इत्युक्ते विषयकृतः विशेषः इत्युक्ते सम्यक्। अस्माभिः तत् स्वीक्रियते एव। जातिकृतः विशेषो भवतु वृत्तौ इति तु न वक्तुं शक्यते इति अग्रे उच्यते। जातिकृतस्तु विशेषः न सम्भवति। कुतः? दोषत्रयम्। सोऽयमिति प्रत्यभिज्ञायां परोक्षत्व अपरोक्षत्वयोः संकरप्रसंगात् साङ्कर्यम् एव परोक्षत्व अपरोक्षत्वयोः जातित्वे बाधकम्। कस्याञ्चित् वृत्तौ परोक्षत्वमस्ति, कस्याञ्चित् वृत्तौ अपरोक्षत्वं वर्तते।
परोक्षत्वम् अपरोक्षत्वं च प्रत्यभिज्ञाने वर्तते। अतः साङ्कर्यं भवति। साङ्कर्यं तु जातित्वे बाधकम् इति अस्माभिः तर्कशास्त्र अध्ययनावसरे गृहीतं भवेत् इति चिन्तयामि। तर्हि साङ्कर्यं वर्तेत इति कृत्वा जातिकृतः विशेषः वृत्तौ वक्तुं न शक्यते। किञ्च द्वितीया युक्तिः अव्याप्यवृत्तित्वं नाङ्गीक्रियते। जातेः व्याप्यवृत्तित्वमेव अव्याप्यवृत्तित्वं नास्ति। तत्र साङ्कर्यं वारयितुं पूर्वपक्षी कदाचित् वदेत् सोऽयं देवदत्तः इत्यत्र तत्तांशे परोक्षत्वम् इदमंशे अपरोक्ष सोऽयं देवदत्तः इति खलु। तर्हि तत्तांशे अस्य ज्ञानस्य परोक्षत्वम् इदमंशे अस्य ज्ञानस्य अपरोक्षत्वम् इति जातिद्वयं युगपत् एकस्मिन् ज्ञाने इत्युक्ते तत्र कः क्लेशः? जातेः व्याप्यवृत्तित्वमेव, जातेः अव्याप्यवृत्तित्वं नास्ति। अव्याप्यवृत्तित्वं नाम स्वात्यन्ताभावसामानाधिकरण्यं। केनचिदंशेन वर्तते केनचिदंशेन न वर्तते इति यत्र वक्तुं शक्यते तत्र अव्याप्यवृत्तित्वं। यथा कपिसंयोगादेः, कपिसंयोगः अग्रावच्छेदेन वर्तते मूलावच्छेदेन नास्ति, अतः संयोगः अव्याप्यवृत्तिः। स्वात्यन्ताभावसामानाधिकरण्यं वक्तुं शक्यते। जातेः तथा नास्ति। जातिस्तु व्याप्यवृत्तिरेव, केनचिदंशेन वर्तते केनचिदंशेन न वर्तते इति जातिस्थले वक्तुं न शक्यते। अतः तत्तांशे परोक्षत्वं भवतु इदमंशे अपरोक्षत्वं भवतु इति प्रकृतस्थले वक्तुं न शक्यते। अव्याप्यवृत्तित्वात् तृतीयः दोषः प्रमात्वादिना संकरप्रसंगाच्च। अयमपि एकः संकरो भवति। कुत्रचित् प्रत्यक्षत्वं वर्तते प्रमात्वं न वर्तते, कुत्रचित् प्रमात्वं वर्तते प्रत्यक्षत्वं न वर्तते, अतः अपि साङ्कर्यं भवति। किञ्च वृत्तेरेव प्रकाशकत्वं भवतु इति खलु तत्र प्रश्नारम्भः। तत्र अन्यदपि समाधानं। किञ्च वृत्तेः जडत्वादेव न प्रकाशकत्वं। भोः, वृत्तिस्तु अन्तःकरणस्य परिणामः खलु। वृत्तिः जडा, तस्याः प्रकाशकत्वं भवतु इति कीदृशः आग्रहः? वृत्तेः जडत्वात् न प्रकाशकत्वम् इति कश्चित्। इतः परम् अन्यः एव प्रकारान्तरेण प्रश्नो वर्तते। अग्रिमः प्रश्नः अपि समीचीनो नास्ति, जातिः एव। तर्हि अद्य अत्रैव समापयामः। कोऽपि प्रश्नः अस्ति वा? नास्ति चेत् समापयामः। मायाकल्पितमातृका मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधिः गोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।